सचिनानन्द सद्गुरो सायिना महाराजगीजय हरिः ओम् अश्वस्थत वा वृष्टाः जगन्नाथूपयामि देवय जने पृथिव्याः मघायत वा मगस्थवा शीर्ष्णे धूपमाघ्रापयामि अग्निर्ज्योतिगाज्योतिषमान् पर्चसा वर्चसमान्न सहस्रदा यत्वा दीपं दर्शयामि दीपानान्तरेण महानैवेद्यं निवेदयामि ्याणदा पर्जोरा परिवोरा अन्यास्ते असमद्ध बन्धु तया पावकोऽसमभ्यज्ञो शिवो भव चतुरस्त्रमण्डलं कृत्वा तदुवर्णैवेद्यपात्रन् निधाय गायत्रीमन्त्रेण पात्रान् प्रोक्षयेत् धेतुदरान् प्रदर्शयेत् सत्यं वर्देन परिहृञ्जामि नैवेद्यं निवेदयामि ॐ प्राणाय स्वाहा ॐ अबाणाय स्वाहा ॐ व्याणाय स्वाहा उदाराय स्वाहा ॐ समाराय स्वाहा ॐ ब्रह्मणे नमः नैवेद्यमध्ये पाणियं समर्पयामि पुनर्नैवेद्यं निवेदयामि ॐ प्राणाय स्वाहा ॐ अपाराय स्वाहा ॐ व्याराय स्वाहा ॐ उदाराय स्वाहा ॐ समाराय स्वाहा ॐ ब्रह्मणे नमः नैवेद्यं समर्पयामि हस्तप्रक्षालनं समर्पयामि मुखप्रक्षालनं समर्पयामि शेषोपचारार्थे प्रार्थनापूर्वकम् नमस्कारं करोमि